मन्मे प्रथमस्य प्रचेतसोऽयं पाञ्चजन्यं बहवः समिन्धते विश्वस्यां विशिप्रविविशिवागुं समेमहे सनोमुञ्चत्वगुं हसः यस्येदं प्राणं निमिषद्यते जति यस्य जातं जलमानं च केवलम् स्तोम्यग्निर्नाथितो जोहवीमि सनोमुञ्चत्वगुंहसः इन्द्रस्य मन्ये प्रथमस्य प्रचेतसो वृत्तघ्नस्तोमा उपममुपागुः यो दाशुषः सुकृतो हवमुपगन्ता सनोमुञ्चत्वगुंहसः यः सङ्ग्रामं नयति संवशीयुधे यः पुष्टानि सगो सृजति त्रयाणि स्तोमेन्द्रन्नाथितो जोहवीमि सनोमुञ्चत्वगुंहसः मन्वे वा मित्रावरुणः तस्य वित्तगुं सत्यौजसा दृगुंहणायन्नुदेथे या राजानगो सरथयाथ उग्रातानो मुञ्चतमागसः यो वागो रथरुजिरश्मिः सत्यधर्मा मिथुश्चरन्तमुपयाति दूषयन्न स्तौमि मित्रावरुणानाथितो जोहवीमितौ नो मुञ्चतमागसः वायोः सभितर्विदधानि मन्महे या वा मन्वग्भृतो यो च रक्षतः यो विश्वस्य परिभूम भवतु स्तौ नो मुञ्चतमागसः उपश्रेष्ठा न आशिषो देवयोर्धर्मे अस्थिरन् स्वामि वायुगो सवितारन्नाथितो जोहवीमितौ नो मुञ्चतमागसः रथीतमौ रथीनामह्वतये शुभङ्गमिष्ठौ सुयमेभिरश्वैः ययोर्वान् देवौ देवेष्वनिशितमोजस्तौ नो मुञ्चतमागसः यदजातं वहतु गोसूर्याया स्त्रिचक्रेण सगुं सदमिच्छमानौ स्तौमि देवावश्विनौ नाथितो जोहवीमितौ नो मुञ्चतमागसः मरुता मन्वे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवन्तु विश्वे आशोनुः वे सुयमानोतये तेन मुञ्चन्त्वेन सह तिक्ममायुधं वीडितगो सहस्वद्दिव्यगो शर्धः पृतनासु जिष्णो स्तौमि देवान् मरुतो नाथितो जोहवीमितेन मुञ्चन्त्वेन सह देवानां मन्वे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवन्तु विश्वे आशोनुः वे सुयमानोतये तेन मुञ्चन्त्वेन सह यदिदं माभिशोचति पौरुषे येन दैव्येन
स्तोमि विश्वान् देवान्नाथितो जो हविभितेन मुञ्चत्वेन सह अनुनोद्यानुमतिरन्विदनुमते त्वं वैश्वानरो न ऊत्या पृष्ठो दिवि ये अप्रथेतामिदेभिरोजोभिर्ये प्रतिष्ठे अभवतां वसूनाम् सौमित्या वा पृथिवीनाथितो जोहवीमितेन मुञ्चतमगुंहसः उर्वीरोदसी परिवकृणोत क्षेत्रस्य पत्नी अधिनो ब्रूयातम् सौमित्या वा पृथिवीनाथितो जोहवीमितेन मुञ्चतमगोहसः यत्ते वयं पुरुषत्राय विष्ठा विद्वागुंसश्च कृमः कच्चनागः कृधे स्वस्मागो अदितेरनागा येनागुंसि शिश्रथो विश्वगग्ने यथा हतत्वसवो गौर्यं चित्पतिषिता ममुञ्चताय जत्रा एवा त्वमस्मत्प्रमुञ्चाव्यगोहः प्राता आर्यज्ञे प्रतरा न आयुः विष्णो रराटगो रराटं विष्णो विष्णो रराटमस्यसि रराटं विष्णो विष्णो रराटमसि रराटमस्यसि रराटगो रराटमसि विष्णो विष्णोरसि रराटगो रराटमसि विष्णो असि विष्णोर्विष्णोरस्यसि विष्णो पृष्ठं पृष्ठं विष्णोरस्यसि विष्णो पृष्ठं विष्णो पृष्ठं पृष्ठं विष्णोर्विष्णो पृष्ठमस्यसि पृष्ठं विष्णोर्विष्णो पृष्ठमसि पृष्ठमस्यसि पृष्ठं पृष्ठमसि विष्णोर्विष्णोरसि पृष्ठं पृष्ठमसि विष्णो असि विष्णोर्विष्णोरस्यसि विष्णोष्ण्यप्त्रे ष्ण्यप्त्रे विष्णोरस्यसि विष्णोष्ण्यप्त्रे विष्णोष्ण्यप्त्रे ष्ण्यप्त्रे विष्णोर्विष्णोष्ण्यप्त्रे स्थस्थष्ण्यप्त्रे विष्णोर्विष्णोष्ण्यप्त्रे स्थः ष्ण्यप्त्रे स्थस्थष्ण्यप्त्रे ष्ण्यप्त्रे स्वविष्णोर्विष्णो स्थष्ण्यप्त्रे ष्ण्यप्त्रे स्वविष्णो ष्ण्यप्त्रे इति ष्ण्यप्त्रे स्थविष्णोर्विष्णो स्थस्थविष्णोस्योस्योर्विष्णोस्तस्थविष्णो स्योः विष्णोस्योर्विष्णोर्विष्णोस्योरस्यसि स्योर्विष्णोर्विष्णोस्योरसि स्योरस्यसि स्योरसि विष्णोर्विष्णोरसि स्योरसि विष्णोः असि विष्णोर्विष्णोरस्यसि विष्णोर्ध्रुवं ध्रुवं विष्णोरस्यसि विष्णोर्
dhruvam vishnar dhruvam dhruvam vishnar vishnar dhruvamasya dhruvam vishnar vishnar dhruvamasi dhruvamasya dhruvam dhruvamasi vaishnavam vaishnavamasya dhruvam dhruvamasi vaishnavam asi vaishnavam vaishnavamasya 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 vaishnavamasi vaishnavamasya vaishnavam vaishnavamasi vishnave vishnave vaishnavam vaishnavamasi vishnave asi vishnave vishnave syasi vishnave tva tva vishnave syasi vishnave tva vishnave tva tva vishnave vishnave tva vedita balkane masi purnayam uttarakshendu vasare govinda rajo bhagavan pradurashir mahamune shriyakandaya kalyana nidhaye nidhaye thinam Shri Venkata Nivasaya Shri Nivasaya Mangalam Okay.
Govinda,
Oh.